सर्वेभ्यो नमो नमः। ओम नमो भगवते वासुदेवाय। श्रीमद्भागवत महात्म्य मूलपाठ पारायणम् अथ तृतीयोऽध्यायः। नारद उवाच ज्ञानयज्ञं करिष्यामि शुकशास्त्रकथोज्ज्वलम् भक्तिज्ञानविरागाणां स्थापनार्थं प्रयत्नतः। कुत्र कार्यो मया यज्ञः स्थलं तद्वाच्यतामिह। महिमा शुकशास्त्रस्य वक्तव्यो वेदपारगैः। कियद्भिर्दिवसैः श्राव्या श्रीमद्भागवती कथा। को विधिस्तत्र कर्तव्यो ममेदं ब्रुवतामितः। कुमारा ऊचुः शृणु नारद वक्ष्यामो विनम्राय विवेकिने। गंगाद्वारसमीपे तु तटमानन्दनामकम् नाना ऋषिगणैर्जुष्टं देवसिद्धनिषेवितम्। नानातरुलताकीर्णं नवकोमलबालुकम्। रम्यमेकान्तदेशस्थं हेमपद्मसुसौरभम्। यस्समीपस्थजीवानां वैरं चेतसि न स्थितम्। ज्ञानयज्ञस्त्वया तत्र कर्तव्यो ह्यप्रयत्नतः। अपूर्वरसरूपा च कथा तत्र भविष्यति। पुरःस्थं निर्बलं चैव जराजीर्णकलेवरम्। तद्वयं च पुरस्कृत्य भक्तिस्तत्रागमिष्यति। यत्र भागवती वार्ता तत्र भक्त्यादिकं व्रजेत्। कथाशब्दं समाकर्ण्य तत्रिकं तरुणायते। सूत उवाच एवमुक्त्वा कुमारास्ते नारदेन समं ततः। गंगा तटं समाजग्मुः कथापानाय सत्वराः। यदा यातास्तटं ते तु तदा कोलाहलोऽप्यभूत्। भूर्लोके देवलोके च ब्रह्मलोके तथैव च। श्रीभागवत पीयूष पानाय रसलं पटाः। धावन्तोऽप्याययुः सर्वे प्रथमं ये च वैष्णवाः। भृगुर्वसिष्ठश्च वनश्च गौतमो मेधातिथिर्देवलदेवरातौ। रामस्तथा गाधिसुतश्च साकलो
मृकण्डुपुत्रा त्रिजपिप्पलादाः योगेश्वरो व्यासपराशरो च छायाशुको जाजलिजह्नुमुख्याः सर्वेऽप्यमी मुनिगणाः सह पुत्रशिष्याः स्वस्त्रीभिराययुरते प्रणयेन युक्ताः वेदान्तानि च वेदाश्च मन्त्रास्तन्त्राः समूर्तयः दश सप्त पुराणानि षट्शास्त्राणि तथा यजुः गंगाद्याः सरितस्तत्र पुष्करादिसरांसि च क्षेत्राणि च दिशाः सर्वा दण्डकादिवनानि च नगादयो ययोस्तत्र देवगन्धर्वदानवाः गुरुत्वात् तत्र नायातान् भृगुशम्बोध्य चानयत् दीक्षिता नारदेनाथ दत्तमाशनमुत्तमम् कुमारा वन्दिता सर्वै निषेदुः कृष्ण तत्पराः वैष्णवाश्च विरक्ताश्च न्यासिनो ब्रह्मचारिणः मुखभागे स्थितास्ते च तदग्रे नारदः स्थितः एकभागे ऋषिगणास्तदन्यत्र दिवौकशः वेदोपनिषदोऽन्यत्र तीर्थान्यत्र स्त्रियोऽन्यतः जय शब्दो नमः शब्दः शंख शब्दस्तथैव च चूडलाजा प्रसूनानां निक्षेपः सुमहानभूत् विमानानि समारुह्य कियन्तो देवनायकाः कल्पवृक्ष प्रसूनैस्तान् सर्वांस्तत्र समाकिरन् सूत उवाच एवं तेष्वेकचित्तेषु श्रीमद्भागवतस्य च माहात्म्यमुचिरे स्पष्टं नारदाय महात्मने कुमारा ऊचुः अथ ते वर्ण्यते स्माभिर्महिमा शुकशास्त्रजः यस्य श्रवणमात्रेण मुक्तिः करतले स्थिता सदा सेव्या श्रीमद्भागवती कथा यस्याः श्रवणमात्रेण हरिश्चित्तं समाश्रयेत् ग्रन्थोऽष्टादशसहस्रो 12 स्कन्धसंहितः परीक्षिच्छुकसंवादः शृणु भागवतं च तत् तावत् संसारचक्रेऽस्मिन् भ्रमते ज्ञानतः पुमान् यावत् कर्णगता नास्ति शुकशास्त्रकथाक्षणम् किं श्रुतेर्बहुभिः शास्त्रैः पुराणैश्च भ्रमावहैः
एकं भागवतं शास्त्रम् मुक्तिदानेन गर्जति। कथा भागवतस्यापि नित्यं भवति यद्गृहे तद्गृहं तीर्थरूपं हि वशतां पापनाशनम्। अश्वमेधसहस्राणि वाजपेयशतानि च शुकशास्त्रकथायाश्च कलां नार्हन्ति षोडशीम्। तावत् पापानि देस्मिन् निवसन्ते तपोधनाः यावन्न श्रूयते सम्यक् श्रीमद्भागवतं नरैः। न गंगा न गया काशी पुष्करं न प्रयागकं शुकशास्त्र कथायाश्च फलेन समतां नयेत्। श्लोकार्धं श्लोकपादं वा नित्यं भागवतोद्भवम् पठस्व स्वमुखेनैव यदीक्षसे परां गतिम्। वेदादिर्वेदमाता च पौरुषं सूक्तमेव च त्रये भागवतं चैव द्वादशाक्षर एव च। द्वादशात्मा प्रयागश्च कालः संवत्सरात्मकः ब्राह्मणाश्चाग्निहोत्रं च सुरर्भिर्द्वादशे तथा। तुलसी च वसन्तस्य पुरुषोत्तम एव च एतेषां तत्त्वतः प्राज्ञैः न पृथग्भाव इष्यते। यस्य भागवतं शास्त्रं वाचयेदर्थतो निशं जन्मकोटि कृतं पापं नश्यते नात्र संशयः। श्लोकार्धं श्लोकपादं वा पठेद्भागवतं च यः नित्यं पुण्यमवाप्नोति राजसूयाश्वमेधयोः। उक्तं भागवतं नित्यं कृतं च हरिचिन्तनं तुलसीपोषणं चैव धेनूनां सेवनं समम्। अन्तकाले तु येनैव श्रूयते सुखशास्त्रवाक् प्रीत्या तस्यैव वैकुण्ठं गोविन्दोऽपि प्रयक्षते। हेमसिंहयुतं चेतत् वैष्णवाय ददाति च कृष्णेन सह सायोज्यं सपुमान् लभते ध्रुवम्। अजन्ममात्रमपि येन सठेन किञ्चित् चित्तं विधाय सुखशास्त्रकथा न पीता चाण्डालवच्च खरवद्वत तेन नीतं मिथ्या स्वजन्म जननी जनि दुःखभाजा। जीवच्छवो निगदितः स तु पापकर्म येन श्रुतं सुखकथा वचनं न किञ्चित् धिक्तं नरं पशुसमं
भुवि भाररूपमेवं वदन्ति दिवि देव समाजमुख्याः। दुर्लभैव कथालोके श्रीमद्भागवतोद्भवा कोटिजन्म समुत्थेन पुण्येनैव तु लभ्यते। तेन योगनिधे धीमन् श्रोतव्या सा प्रयत्नतः दिनानां नियमो नास्ति सर्वदा श्रवणं मतम्। सत्येन ब्रह्मचर्येण सर्वदा श्रवणं मतम्। अशक्यत्वात् कलौ बोध्यो विशोषोऽत्र सुखाज्ञया विशेषोऽत्र सुखाज्ञया। मनोवृत्ति जयश्चैव नियमाचरणं तथा दीक्षां कर्तुमशक्यत्वात् सप्ताह श्रवणं मतम्। श्रद्धातः श्रवणे नित्यं माघे तावत्थियत् फलम् तत्फलं सुखदेवेन सप्ताह श्रवणे कृतम्। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। ओम नमो भगवते वासुदेवाय। मनसश्चाजयाद्रोगात् पुंसां चैवायुषः क्षयात् कलेर्दोषबहुत्वाच्च सप्ताह श्रवणं मतम्। यत्फलं नास्ति तपसा न योगेन समाधिना अनायासेन तत्सर्वं सप्ताह श्रवणे लभेत्। यज्ञाद् गर्जति सप्ताह सप्ताहो गर्जति व्रतात् तपसो गर्जति प्रोच्चैस्तीर्थान् नित्यं हि गर्जति। योगाद् गर्जति सप्ताहो ध्यानान् ज्ञानाच्च गर्जति। किं ब्रूमो गर्जनं तस्य रे रे गर्जति गर्जति। शौनक उवाच साश्चर्यमेतत् कथितं कथानकम् ज्ञानादिधर्मान् विगणय्य साम्प्रतम्। निःश्रेयसे भागवतं पुराणं जातं कुतो योगविदादिसूचकम्। सूत उवाच यदा कृष्णो धरां त्यक्त्वा स्वपदं गन्तुमुद्यतः एकादशं परिश्रुत्या व्ययुद्धवो वाक्यमब्रवीत्। उद्धव उवाच त्वं तु यास्यसि गोविन्द भक्तकार्यं विधाय च मच्चित्ते महती चिन्ता तां धृत्वा शुकमावह। आगतोऽयं कलिर्घोरो भविष्यन्ति पुनः खलाः तत्संगेनैव सन्तोऽपि गमिष्यन्त्युग्रतां यदा। तदा भारवती भूमिर्
गोरूपेयं कमाश्रयेत् अन्यो न दृश्यते त्राता त्वत्तः कमललोचन। अतः सत्सु दयां कृत्वा भक्तवत्सलमाव्रज भक्तार्थं सगुणो जातो निराकारोऽपि चिन्मयः। त्वद्वियोगेन ते भक्ताः कथं स्थास्यन्ति भूतले निर्गुणोपासने कष्ट मता किञ्चित् विचारय। इत्युद्धवा वचः श्रुत्वा प्रभासे चिन्तयद्धरिः भक्तावलम्बनार्थाय किं विधेयं मयेति च। स्वकीयं यद्भवेत् तेजस् तच्च भागवते दधात् तिरोधाय प्रविष्टोऽयम् श्रीमद्भागवतार्णवम्। तेनेयं वाङ्मयी मूर्तिः प्रत्यक्षा वर्तते हरेः सेवनात् श्रवणात् पाठात् दर्शनात् पापनाशिनी। सप्ताश्रवणं तेन सर्वेभ्योऽप्यधिकं कृतं साधनानि तिरस्कृत्य कलौ धर्मोऽयमीरितः। दुःख दारिद्र्य दौर्भाग्य पाप प्रक्षालनाय च काम क्रोध जयार्थं हि कलौ धर्मोऽयमीरितः। अन्यथा वैष्णवी माया देवैरपि सुदुस्त्यजा कथं त्याज्या भवेत् त्वम्भिः सप्ताहोतः प्रकीर्तितः। कथं त्याज्या भवेत् पुंभिः सप्ताहोतः प्रकीर्तितः। सूत उवाच एवं नगाश्रवणोरुधर्मे प्रकाश्यमाने ऋषिभिः सभायाम् आश्चर्यमेकं समभूत् तदानीं तदुच्यते संशृणु सौनकत्वम्। भक्तिः सुतौ तौ तरुणौ गृहीत्वा प्रेमैकरूपा सहसा विरासीत्। श्रीकृष्ण गोविंद हरे मुरारे नाथेति नामा निमुर्वदन्ति। तां चागतां भागवतार्थभूषाम् सुचारुवेषां ददृशुः सदस्याः कथं प्रवेशा कथमागतेयम् मध्ये मुनीनामिति तर्कयन्तः। ऊचुः कुमारा वचनं तदानीं कथार्थतो निष्पतिताधुनेयम्। एवं गिरा सा शशुता निशम्य सनत्कुमारं निजगादनम्रा। भक्ति
इति उवाच भवद्भिर्देव कृतास्मि पुष्टा कलिप्रणष्टापि कथारसेन क्वाहं तुत्तिष्ठाम्यधुना ब्रुवन्तु ब्राह्मा इदं तां गिरमुचिरेते भक्ते सुगोविन्दस्वरूपकर्त्री प्रेमैकधात्री भवरोगहन्त्री सा त्वं च तिष्ठस्व सुधैर्यसंश्रया निरन्तरं वैष्णवमानसानि ततोऽपि दोषाः कलिजा इमे त्वां द्रष्टुं न शक्ताः प्रभवोऽपि लोके एवं तदाज्ञावसरेऽपि भक्ते तदा निषण्णा हरिदासचित्ते सकलभुवनमध्ये निर्धनास्तेऽपि धन्या निवसति हृदयेषां श्रीहरेर्भक्तिरेका हरिरपि निजलोकं सर्वथा तो विहाय प्रविशति हृदि तेषां भक्तिसूत्रोपनद्धा ब्रूमोद्यते किमधिकं महिमानमेवं ब्रह्मात्मकस्य भुवि भागवताभिधस्य यत्संश्रयान्निगदिते लभते सुभक्ता श्रोतापि कृष्ण समता मलमन्यधर्मैः श्रोतापि कृष्ण समता मलमन्यधर्मैः। श्री पद्मपुराणे उत्तरखंडे श्रीमद्भागवत महात्म्ये भक्ति कष्ट निवर्तन नाम ओम नमो भगवते वासुदेवाय।